गुणिनाप्यहं सूत्रं महतां च महानहं सूक्ष्माणामप्यहं जीव दुर्जयानामहं मनः हिरण्यगर्भो वेदानां मन्त्राणां प्रणवस्त्रिवेत् अक्षराणामकारोऽस्मि पदानिच्छन्दसामहम् इन्द्रोऽहं सर्वदेवानां वसुनामास्मि हव्यवात् आदित्यानामहं विष्णु रुद्राणां नीललोहितः ब्रह्मर्षीणां भृगुरहं राजर्षीणामहं मनो देवर्षीणां नारदोऽहं हविर्धान्यास्मि धेनुषु सिद्धेश्वराणां कपिलः सुपर्णोऽहं पतत्रिणां प्रजापतीनां दक्षोऽहं पितॄणामहमर्यमा मां विद्धयुद्धवदैत्यानां प्रह्लादामसुरेश्वरम् सोमं नक्षत्रौषधीनां धनेशं यक्ष रक्षसाम् ऐरावतं गजेन्द्राणां यादसां वरुणं प्रभुं तपतां युमतां सूर्यं मनुष्याणां च भूपतिम् उच्चैःस्रावस्तुरङ्गाणां धातूनामस्मि काञ्चनं यमः संयमतां चाहं सर्पाणामस्मि वासुकिः नागेन्द्राणामनन्तोऽहं मृगेन्द्रः सिंहिदष्टिणाम् आश्रमाणामहं त्वर्य वर्णानां प्रथमो नघ तीर्थानां स्रोतसां गङ्गा समुद्रः सरसामहम् आयुधानां धनुरहं त्रिपुरघ्नो धनुस्मतां धिष्ण्यानामस्म्यहं मेरुर्गहानानं हिमालयः वनस्पतीनामस्वत्थ ओषधीनामहं यवः पुरोधतां वसिष्ठोऽहं ब्रह्मस्थ्यानां बृहस्पतिः कन्दोऽहं सर्वसेनान्याम् अग्रण्यां भगवानजः यज्ञानां ब्रह्मयज्ञोऽहं व्रतानां विहिसन्नम वायव्यग्न्यर्काम्बुगात्मा शुचीनामप्यहं शुचिः योगो नामातसंरोधो मन्त्रोऽस्मि विजिगीषताम् आन्वीक्षिके कौशलानां विकल्पख्यातिवादिनां स्त्रीणां तु शतरूपाहं पुंसां स्वायम्भुवो मनुः नारायण मुनीनां च कुमारो ब्रह्मचारिणां धर्माणामास्मि सन्न्यासः क्षेमाणामा बहिर्मतिः गुह्यानां सुन्नतां मौनं मिथुनानामजस्त्वहं संवत्सरोऽस्म्यनिमिषां मृतूनां मधुमाधवौ मासानां मार्गशीर्षोऽहं नक्षत्राणां तथा भिजेत् अहं युगानां च कृतं धीराणां देवलोसितः द्वैपायनोऽस्मि व्यासानां कवीनां काव्य आत्मवान् वासुदेवो भगवतां त्वं तु भागवते स्वहं किं पुरुषाणां हनुमान् विद्याधाणां सुदर्शनः रत्नानां पद्मरागोऽस्मि पद्मकोशः सुपेशसां कुशोऽस्मि दर्भजातीनां गव्यमाज्यं भवेस्वहम् व्यवसायिनामहं लक्ष्मेः कितवानां छलग्रह तितिक्षास्मि तितिक्षूणां सत्त्वं सत्त्ववतामहम् अजोसहो बलवतां कर्माहं विद्धि सात्वतां सात्वतां नवमूर्तीनां अधिमूर्तिरहं परा विश्वावसो पूर्वचित्तिर्गन्धर्वाप्सरसामहम् भूधराणामहं स्थैर्यं गन्धमात्रमहं भुवः अपां रसश्च परमस्तेजस्थीनां विभावसुः प्रभाः सूर्येन्दुताराणां सप्तोऽहं नभसः परः ब्रह्मण्यां बलिरहं वीरा वीराणामहमर्जुनः भूतानां स्थितिरुत्पत्तिरहं वै प्रतिसङ्क्रमः गतत्युक्तुक् सर्वोपादानानन्दस्पर्शलक्षणम् आस्वादश्रुत्यवघ्राणामहं सर्वेन्द्रियेन्द्रियं पृथिवी वायुराकाश आपो ज्योतिरहं महान् विकारः पुरुषोऽव्यक्तं रजसत्त्वं तमः परम् अहमेतत् प्रसङ्ख्यानं ज्ञानं तत्त्वविनिश्चयः महेश्वरेण जीवेन गुणेन गुणिना विना सर्वात्मनापि सर्वेण न भावो विद्यते क्वचित् सङ्ख्यानं परमाणूनां काले न क्रियते मया न तथा मे विभूतीनां सृजतोऽन्नानिकोटिशः तेजः श्रीकीर्तिरैश्वर्यं हृष्ट्यागः सौभगं भगः वीर्यं तितिक्षाभिज्ञानं यत्र यत्र समेंशकः एतास्ते कीर्तितः सर्वः सङ्क्षेपेण विभूतयः मनोविकारा एवैते यथा वाचाभिधीयते
Vacham yaccha mano yaccha pranam yacchendriyani cha atma namatmana yaccha na bhuyah kalpase dhvane yove vangmanasi samyak sanyacchanti ayatehi tasya vratam tapodanam sravatya magatam bhuvat tasman mano vachah pranan niyacche matparayanah madbhakti yuktaya buddhya ततः परिसमाप्यते इति श्रीमद्भागवते महापुराणे पारमहंस्याम संहितायाम् एकादश स्कंधे षोडशोऽध्यायः अथ सप्तदशोऽध्यायः उद्धव उवाच यस्त्वयाभिहितः पूर्वं धर्मस्तद्भक्तिलक्षणः वर्णासमाचारवतां सर्वेषां द्विपदामपि यथानुष्ठीयमानेन त्वयि भक्तिनृणां भवेत् स्वधर्मेणारविन्दाक्ष तत्समाख्यातुमर्हसि पुरा किल महाबाहो धर्मं परमकं प्रभो यत्तेन हंसरूपेण ब्रह्मणेभ्यः तथा माधव स इदानीं सुमहता काले नामित्रकर्षन न प्रायो भविता मर्त्यर् लोके प्रागनुशासितः वक्ता कर्ता विता नान्यो धर्मस्याच्युत्तते भुवि सभायामपि वैरिच्याम् यत्त मूर्तिधरा कलाः कर्त्रा वित्रा प्रवक्त्रा च भवता मधुसूदन यत्ते महीतले देव विनष्टम् कः प्रवक्षते तत्त्वम् न सर्वधर्मज्ञ धर्मस्तद्भक्तिलक्षणः यथा यस्य विधीयेत तथा वर्णय मे प्रभो श्रीशुक उवाच इत्थं स्वयभूत्य मुख्येन पृष्टः स भगवान् हरिः प्रीता क्षेमाय मर्त्यानां धर्मानाः सनातनाम् श्रीभगवानुवाच धन्य एष तव प्रश्नो नेश्रेयः सकरो नृणाम् वर्णासमाचारवतां तमुद्धव निबोध मे आदौ कृतयुगे वर्णो नृणां हंस इति स्मृतः कृत्यकृत्यः प्रजा जात्या तस्मात् कृतयुगं विदुः वेदः प्रणव एवाग्रे धर्मोऽहं वृषरूपधृक् उपासते तपोनिष्ठौ हंसं मां मुक्तिकिल्बिषाः प्रेतामुखे महाभाग प्राणान्मे हदयात्रयी विद्याप्रादुर्भूतस्य अहमासं त्रिविन्मखः विप्रक्षत्रियद्विक्षुद्र मुखबाहुरुपादजाः वैराजात्पुरसा जाता य आत्माचारलक्षणाः गृहाश्रमो जघनतो ब्रह्मचर्यं हृदो मम वक्षस्थानाद्वने वासो न्यासः श्रीशाणे संस्थितः वर्णानामश्रमाणां च जन्मभूम्यनुसारिणी आसन् प्रकृतयोनृणां नीचर्नीचोत्तमोत्तमाः क्षमोदमस्तपः शौचं सन्तोषक्षान्तिरार्जवम् मदभक्तिश्च दया सत्यं ब्रह्मप्रक्तयस्त्विमाः तेजो बलं धृति शौर्यं धृतिक्षोदार्यमुद्यमः स्थैर्यं ब्रह्मण्यतैश्वर्यं क्षत्रप्रकृतयस्त्विमाः आस्तिक्यं दाननिष्ठा च अदम्बो ब्रह्मसेवनम् आतुष्टिर्रथोर्पचयेत् वैश्यप्रकृतयस्त्विमाः शुश्रूषणं द्विजगवां देवानां चाप्यमायया तत्र लब्धेन सन्तोषः शूद्रप्रकृतयस्त्विमाः अशौचमान्यतं स्थेयं नास्तिक्यं शुष्कविग्रहः कामः क्रोधश्च तर्षश्च स्वभावोऽन्ते वशायिना अहिंसा सत्यमस्तेयं कामक्रोधलोभता भूतप्रियतिहेता च धर्मोऽयं सार्ववर्णिकः द्वितीयं प्राप्य नु पूर्व्या जन्मोपनयनं द्विज वसनगुरुकुले दान्तो ब्रह्माधीत चाहुतः मेखलाजिनदण्डाक्ष ब्रह्मसूत्रकमण्डलून् जलितोधोत तद्वासो रक्तपीठ कुशान् दधत् स्नानभोजान होमेषु जपोच्चारे च वाग्यतः न छिन्द्यानन्न खरोमाणि कक्षोपस्थगतान्यपि रेतो नावकरे जातो ब्रह्मव्रतदरः स्वयम् अवकीर्णवगाहप्सो यथा सुस्त्रीपदीं जपेत् अग्न्यर्काचार्य गोविप्र गुरुवृद्धसुराच्छुचिः समाहिता उपासीत सन्धे च यद्वाग्जपन् आचार्यं मां विजानीयान् नावमन्येत कर्हि चेत् नामत्यर्बुद्ध्यया सूयेत् सर्वदेवमयो गुरुः
सायं प्रातरुपानीय भैक्ष्यं तस्मै निवेदयेत् याचन्यत्तप्यनुज्ञातम् उपयुञ्जीत संयतः सुश्रूमाणात् आचार्यं यतोपासीदनीचवत्।